योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमादरणीयाः प्रातस्मरणीयाः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य एतस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासंगिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं परमपावनेऽस्मिन् श्रावणमासे शुक्लपक्षे प्रतिपत् भृगुवासरे एतदनुसारं जुलै मासस्य 25तमे दिनाङ्के 25 वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा श्रावणमासनिमित्तं च प्रणामान् कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकम् एतस्य मङ्गलग्रन्थस्य मङ्गलमयीं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः विवेकचूडामणौ मानवजीवनस्य लक्ष्यं किं कल्याणं कुत्र एवं च कार्यं किम् एतस्मिन् सन्दर्भे आदौ शारीरिकीं स्थितिं प्रतिपादयन्ति ततः परम् अस्माकम् ऊर्ध्वगतिः भवेत् तदर्थं ते प्रेरयन्ति। तर्हि अस्माभिः ज्ञातं यदिदं शरीरम् इदं गात्रम् इदं कलेवरम् एतद् यदस्ति तत् कदाचित् कुत्रचित् केनचित् व्याजेन नीचमपि वर्तते वन्द्यमपि अस्ति। तर्हि शरीरस्य यद् मुख्यं कार्यं वर्तते मुख्यं दायित्वमस्ति तेन शरीरेण यत् कर्तव्यमस्ति तद् यदि अस्माभिः न क्रियते चेदिदं शरीरं निन्द्यमस्ति। एवं च अनेनैव शरीरेण साधना आराधना उपासना इत्यादिकं सर्वं भवति चेत् इदं शरीरं वन्द्यमस्ति। अत्र उक्तं मात्रा पित्रोर्मलोद्भूतं मलमांसमयं वपुः त्यक्त्वा चाण्डालवद्दूरं ब्रह्मीभूय कृती भव। तर्हि शास्त्रेषु बहुधा प्रोक्तं वर्तते यदिदम् अनेन शरीरेण किं कर्तव्यमस्ति।
श्रीमद्भागवत महापुराणे नवम स्कंधे अम्बरीश चरित्रे उक्तं वर्तते यद् एतस्य शरीरस्य केन प्रकारेण प्रयोगः कर्तव्यः अस्ति इति। तद्वत् सुभाषितकारैः अपि बहुधा प्रोक्तं वर्तते यद् एतस्य शरीरस्य मुख्यं कार्यं किम्। यदि अनेन शरीरेण एतस्मिन् शरीरे यानि अंगानि सन्ति तेभ्यः अंगेभ्यः यद्यद् कर्तव्यमस्ति तत्तत् तस्मिन् तस्मिन् समये न क्रियते चेदिदं शरीरं निन्द्यमस्ति। यथा हस्तौ दानविवर्जितौ श्रुतिपुटौ सारस्वतद्रोहिणौ नेत्रे साधुविलोकनेन रहिते पादौ न तीर्थंगतौ अन्यायार्जितवित्तपूर्णमुदरं गर्वेण तुंगं शिरो रेरे जम्बुक मुञ्च मुञ्च सहसा नीचं सुनिन्द्यं वपुः। तर्हि भगवत्पादाः कथयन्ति शरीरस्य मोहः न कर्तव्यः अपितु ब्रह्मीभूय कृती भव, ब्रह्मतत्त्वे एकनिष्ठो भव, कृतकृत्यो भव, आत्मानं धन्यं मत्वा त्वया अग्रे काचित् यात्रा कर्तव्या वर्तते। इतः परं भगवत्पादाः कथयन्ति घटाकाशं महाकाशः इवात्मानं परात्मनि विलाप्याखण्डभावेन तूष्णीं भव सदा मुने। एवं प्रकारेण श्लोकः वर्तते अग्रिमः विवेकचूडामणौ। तर्हि आदौ पदच्छेदः। घटाकाशं महाकाशे इव आत्मानं परमात्मनि विलाप्य अखण्डभावेन तूष्णीं भव सदा मुने इति पदच्छेदः। तर्हि एतस्मिन् श्लोके भगवत्पादेन संबोधनं प्रयुक्तमस्ति मुने। त्वया शरीरं जितं मुनिपदं प्राप्तं। विगते श्लोके अस्माभिः यद् ज्ञातं तेनाधारेण अत्र भगवत्पादाः कथयन्ति हे मुने त्वं सदा भव। तर्हि सदा भव अर्थात् सदा कीदृशो भव। त्वदीयं मुख्यं कार्यं किं, त्वया किं कर्तव्यमस्ति। तर्हि अत्र द्वौ शब्दौ प्रयुक्तौ स्तः। एकः शब्दः अस्ति घटाकाशः, द्वितीयः शब्दः अस्ति महाकाशः। आकाशतत्त्वं वर्तते घटाकाशं महाकाशम्। अपरापि एकः शब्दः अस्ति अत्र न प्रयुक्तः वर्तते, अस्माभिः परम्परया श्रुतः वर्तते मठाकाशः। तर्हि घटाकाशम् अर्थात् एकः घटः भवति, कुम्भः भवति। यदि तस्मिन् कुम्भे जलं नास्ति, कदाचिदस्ति चेत् अर्धः कुम्भः अस्ति, तर्हि यः अर्धः रिक्तः कुम्भः अस्ति वा पूर्णतया जलेन रहितः कुम्भः अस्ति चेत् तस्मिन् कुम्भेपि एकम् आकाशं भवति। आकाशतत्त्वस्य यत् स्वरूपं शास्त्रेषु निरूपितं वर्तते, वर्तमानकाले जनाः तथा विचारयन्ति यद् गृहात् बहिर्निर्गत्य अस्माभिः उपरि यद् आकाशतत्त्वम् अवलोक्यते तत् तत्त्वमेव आकाशतत्त्वम् अस्ति, किन्तु तथा नास्ति। तर्हि घटः अस्ति, कुम्भः अस्ति, तस्मिन् कुम्भे जलं नास्ति, रिक्तः कुम्भः अस्ति। तर्हि रिक्तः कुम्भः अस्ति इति अस्माभिः तदर्थम् उच्यते यत् तत्र जलं नास्ति, नान्यथा कुम्भः रिक्तः न भवति कदापि। कुम्भे जलतत्त्वं नास्ति इति वक्तुं शक्यते, किन्तु कुम्भः रिक्तः अस्ति इति वक्तुं न शक्यते।
कारणं तस्मिन् समयेपि घटे आकाशतत्त्वं तु भवत्येव। आकाशतत्त्वमस्ति। तर्हि सीमितस्य कुम्भे स्थितस्य आकाशतत्त्वस्य त्वया तत्रैव न स्थेयं वर्तते। तदाकाशं यथा पुनः यदा घटः कुम्भः भग्नः भवति तर्हि घटे यद् आकाशतत्त्वं भवति तदाकाशतत्त्वं पुनः मठे आगच्छति। मठे अर्थात् प्रकोष्ठे, आश्रमे, अस्माकं निवासस्थाने यत्र वयं भवामः तत्रापि एकम् आकाशतत्त्वं भवति। यस्मिन् प्रकोष्ठे वा इदानीं वयं यत्र स्थिताः अस्माभिः एकः भावः कर्तव्यः। यद् एकः कुम्भः अस्ति, घटः अस्ति, तस्मिन् घटे आकाशतत्त्वमस्ति, तर्हि घटस्य यावान् आकारः वर्तते तावद् आकाशतत्त्वं तत्र अस्ति इति वक्तुं शक्यते। किन्तु यदा घटः भग्नः तर्हि घटे यत् सीमितम् आकाशतत्त्वम् आसीत् तत् पुनः मठे आगतं। मठे अर्थात् प्रकोष्ठे, गृहे, यत्र अस्माकं स्थितिः वर्तते तत्र वातावरणे आगतं। किन्तु यदा इदं गृहम्, अयं प्रकोष्ठः, अयं मठः वा अयम् आश्रमः एतदपि न भवति चेत् एतस्य आकाशतत्त्वस्य पुनः विलीनीकरणं भवति महाकाशे, अर्थात् विस्तृतम् आकाशम्, अर्थात् ब्रह्माण्डम्। तर्हि यदाकाशं घटे आसीत् तदाकाशं मठे आगतं, यदाकाशं मठे आसीत् तदाकाशं महाकाशत्वेन। यथा अस्माकं पार्श्वे एकः जलबिन्दुः भवति, तत् जलबिन्दु तत्तत्त्वं सः जलबिन्दुः अस्माभिः कदाचित् कुत्रचित् पात्रे स्थापितं, तर्हि तत् जलं तत्र, किन्तु तदेव तत्त्वं, तज्जलतत्त्वं सः बिन्दुः यदा एकवारं पूर्णतया समुद्रे मिलति तर्हि यः एकः एव बिन्दुः आसीत् स इदानीं सिन्धुः अस्ति। इदानीं बिन्दुः नास्ति, सिन्धुः अस्ति। एकेन बिन्दुना समुद्रस्य संज्ञा न प्राप्यते, किन्तु यदा समुद्रं मिलति तस्मिन् समये तु सः बिन्दुः सिन्धुः भवत्येव। तद्वत् यावत् कालपर्यन्तम् अस्माकं शरीरे जीवतत्त्वं वर्तते तावत् कालपर्यन्तं घटाकाशः वा घटाकाशं। किन्तु यदा एतस्मात् शरीरात् आत्मतत्त्वं बहिर्निर्गच्छति तदानीं महाकाशे अर्थात् परमात्मनि इदं विलीनं भवति, इदं तत्त्वं विलीनं भवति। अत्र भगवत्पादाः अपि मुनि इति संबोधनेन, मुने इति संबोधनेन तथा एव ते प्रेरयन्ति यत् घटाकाशं महाकाश इवात्मानं परात्मनि विलाप्याखण्डभावेन। अत्र विलाप्य अर्थात् विलीनीकरणं, विलीनीकरणं। यथा अग्निस्फुलिङ्गः भवति तर्हि अग्निस्फुलिङ्गः सदा सर्वदा इच्छति यद् मया आकाशे विद्यमानं यत् सूर्यतत्त्वं वर्तते, प्रकाशतत्त्वम् अस्ति, या ज्योतिः, तद् मम लक्ष्यं, मया तत् प्राप्तव्यमस्ति, मम गन्तव्यस्थानं तदस्ति। अतः यदा कदापि अस्माभिः अग्निः प्रज्वाल्यते अग्निः ऊर्ध्वमेव गच्छति। किमर्थं? तस्य महाकाशं तत्र वर्तते। यथा एकः जलबिन्दुः भवति तस्य जलबिन्दुनः अपि इच्छा तु तादृशीरेव भवति, मया यथा कथमपि सागरं गन्तव्यमस्ति। अतः वयं वदामः आकाशात् पतितं तोयं यथा गच्छति सागरं, सर्वदेव नमस्कारः केशवं प्रति गच्छति। तद्वत् जलतत्त्वस्यापि यदि इच्छा वर्तते यद् मया
सिन्धुं प्रति गन्तव्यमस्ति, समुद्रं प्रति गन्तव्यमस्ति, सागरं प्रति गन्तव्यमस्ति, महासागरं प्रति गन्तव्यमस्ति। कारणं मम गन्तव्यस्थानं तदस्ति। तद्वत् जीवात्मनः अपि कश्चित् एकः परमात्मा एकः तादृशः वर्तते या गन्तव्यस्थानभूतः अस्ति। तर्हि जीवात्मनः गन्तव्यस्थानं किमस्ति? परमात्मा। यथा इदं शरीरं कालक्रमेण पुनः श्मशानं गच्छति, तर्हि शरीरस्य केवलं शरीरस्य ध्यानेन श्रोतव्यं, केवलं शरीरस्य गन्तव्यस्थानं किमस्ति? तर्हि श्मशानभूमिः गन्तव्यस्थानं वर्तते। अतः प्रथमवारं कदाचित् अस्माभिः एतादृशस्य शब्दस्य प्रयोगः क्रियते, किन्तु परमात्मा प्रेरयति इति कृत्वा कदाचित् क्रियते। तर्हि विचारः एकः तादृशः आगच्छति यत् श्मशानभूमिः तदर्थमेव अपरं किमपि नाम देयमस्ति चेत् किं नाम दातुं शक्यते? तर्हि शरीराणां समुद्रः एतद् वक्तुं शक्यते। कारणं सर्वाण्यपि शरीराणि अस्माकं तु तत्रैव गच्छन्ति। सनातनधर्मे तु शरीरस्य अग्निसंस्कारः कर्तव्यः इत्येवं संकल्पना अस्ति। तर्हि कदाचित् दृष्ट्या अवलोकनेन श्मशानभूमिः बहु लघ्वी अस्ति, लघुस्थानं वर्तते, किन्तु तथापि बहूनि शरीराणि तत्र गच्छन्ति, तत्र च शरीराणां विलीनीकरणं भवति इति कृत्वा सा भूमिः शरीराणां समुद्रः। तत्र विविधानि शरीराणि गच्छन्ति। केवलम् अस्माभिः तत्र इदानीं सोमनाथं प्रति गम्यते, त्रिवेणीसङ्गमतटे या श्मशानभूमिः वर्तते, कदाचित् कश्चित् पृच्छति यद् एतावत् कालपर्यन्तम् एतस्यां भूमौ एतस्मिन् स्थाने कियन्ति शरीराणि भस्मीभूतानि जातानि कथयन्तु। गणनां कर्तुं न शक्यते, कल्पनामपि कदाचित् कर्तुं न शक्यते। तर्हि श्मशानभूमिः अपि शरीराणां सागरः वर्तते, समुद्रः वर्तते इति वक्तुं शक्यते। यथा एकः जलबिन्दुः समुद्रम् अभिलषति, समुद्रं प्रति गच्छति, तद्वत् शरीरमपि श्मशानं प्रति गच्छति। अत्र भीष्मशतं दग्धं, पाण्डवानां शतत्रयं, द्रोणं दशसहस्रं तु कर्णसंख्या न विद्यते। एतादृशः एकः श्लोकः महाभारते अस्ति। कियन्ति शरीराणि? वास्तविकरूपेण तु तथा उक्तं वर्तते यद् इयं भूमिः महाश्मशानमस्ति। महाश्मशानं, महाश्मशानम् इत्यस्य संज्ञा का भवति? यद् वयं न जानीमः, अस्माकं निवासः यत्र वर्तते तस्मिन् स्थाने पुराकाले केषाञ्चित् शरीराणाम् अपि अग्निदाहः सञ्जातः अस्ति वा न इति। महाभारते तथा उक्तं वर्तते यद् महाश्मशानं, महाश्मशानम् इत्यस्य एकः अर्थः भवति यत् श्मशानं गत्वा पुनः तत् श्मशानं प्राप्तव्यं न भवति, तादृशं श्मशानं महाश्मशानम्। तर्हि श्मशानविषये अस्माभिः कदाचित् पूर्वम् एवं प्रकारेण कल्पना न कृता स्यात् यत् श्मशानभूमिः अपि शरीराणां समुद्रः वर्तते, तत्र बहूनि शरीराणि गच्छन्ति। तर्हि यत्र अस्माकं निवासः वर्तते कदाचित् कुत्रचित् कस्मिंश्चित् समये अत्रापि विविधानि शरीराणि ज्वालितानि स्युः, तेषां शरीराणाम् अग्निसंस्कारः जातः स्यात्। कारणं महाभारते तथा उक्तं वर्तते, अत्र भीष्मशतं दग्धं, पाण्डवानां शतत्रयं। तर्हि महाभारते तु एकः एव भीष्मः वर्तते, पाण्डवानां शतत्रयमेव उक्तं, द्रोणं दशसहस्रं तु कर्णसंख्या न विद्यते। कियन्तः कर्णाः अत्र भूमौ अग्निसंस्कारं प्राप्तवन्तः इति वयं न जानीमः, किन्तु महाश्मशानम् एवमपि अस्ति एकः शब्दः प्रयोगः।
श्मशानशब्दस्य अर्थः एव तादृशः भवति। श्मशानशब्दस्य कः अर्थः भवति? शवानां शयनं यत्र अस्ति तत् श्मशानं, शवानां मृतशरीराणां यत्र शयनं, शरीरं मृतमस्ति किन्तु तत् शरीरं तत्र स्वपीति, पश्चात् पुनः तत्र जागरणं न भवति, स्वपीति अर्थात् स्वपीति शयनं करोति। तर्हि शवानां शयनम् इति श्मशानम्। तर्हि अत्र भगवत्पादाः कथयन्ति यत् घटाकाशं महाकाशे इवात्मानं परात्मनि, यथा घटे स्थितम् आकाशं महाकाशे विलीनं भवति तद्वत् जीवात्मा अपि परमात्मनि विलीनः भवति। तदेव तव लक्ष्यं वर्तते। तदर्थमत्र उक्तं विलाप्य अर्थात् विलीनं कृत्वा आत्मतत्त्वं त्वया तत्र योजनीयं वर्तते। घटे यद् आकाशतत्त्वं वर्तते, यदि तत्र पृच्छा क्रियते, हे घटाकाश तव का इच्छा अस्ति, तर्हि घटे स्थितम् आकाशं वदति अहं महाकाशे विलीनं भवितुम् इच्छामि, अहं बुभूषामि, अर्थात् महाकाशे विलीनं भवितुम् इच्छामि। तस्य आकाशतत्त्वस्यापि तादृशी इच्छा भवति। तर्हि अस्माभिरपि अर्थात् जीवात्मना कीदृशी इच्छा कर्तव्या? तर्हि इयमेव इच्छा कर्तव्या यत् एतस्मिन् पिण्डे एतस्मिन् शरीरे यद् जीवतत्त्वं यद् आत्मतत्त्वम् अस्ति तस्य विलीनीकरणं भवेत् परमात्मनि, विभौ, सोमनाथे। एवं प्रकारेण अस्माकं विलीनीकरणं भवेत्। विलाप्य अखण्डभावेन, अखण्डभावेन नैनन्तर्येण तैलबिन्दुरिवाम्भसा, अखण्डतैलधारया, तद्वत् अखण्डबुद्ध्या। यथा मन्दिरे एकः दीपः भवति, अखण्डदीपः, अखण्डज्योतिः। तत्र पूज्यपादानां दादाजी चरणानां या एका परमपवित्रा भूमिः वर्तते, भागवत विद्यापीठेपि रसराजप्रभोः सान्निध्ये एकस्मिन् भागे अखण्डदीपः प्रज्वलितः वर्तते, वर्षेभ्यः वर्तते। सोमनाथ मन्दिरेपि अस्माभिः तादृशस्य अखण्डदीपस्य दर्शनं कर्तुं शक्यते, तत्रापि वर्तते। एतादृशेषु स्थानेषु यः अखण्डदीपः भवति, पुनः कदाचित् कुत्रचित् नूतनमन्दिरनिर्माणं भवति, तस्मिन् मन्दिरेपि यदा कश्चिदेका दीपज्योतिः स्थापनीया भवति, तस्मिन् समये ते अर्थात् नूतनमन्दिरस्य ये कार्यकर्तारः भवन्ति, ये भक्ताः भवन्ति, ये श्रद्धालवः भवन्ति, ते सर्वेपि एतादृशेषु मन्दिरेषु या ज्योतिः वर्तते, यः दीपः वर्तते, तस्मात् ज्योतिर्ग्रहणं कृत्वा ज्योतिर्गृहीत्वा पुनः तत्र नूतनदेवालये यदा दीपप्रज्वालनं कर्तव्यं भवति तदानीं ते कुर्वन्ति। तर्हि अखण्ड भावेन त्वया स्मरणं कर्तव्यम्। एवं च अत्र श्लोके एकः शब्दः महत्त्वपूर्णः प्रयुक्तः वर्तते, तूष्णीं भव। शास्त्रं कथयति यथा यथा मनुष्यः प्रबुद्धः भवति तथा तथा सः मौनं प्रति गच्छति। बहु वाचालः न भवति, बहु अधिकं न वदति। वदति चेत् शास्त्रवचनानि एव वदति। लौकिकव्यवहारविषये प्रायः सः महानुभावः मौनं धरति। वदति चेत् शास्त्रं वदति, न वदति चेत् मौनेन तिष्ठति। तर्हि अत्र शब्दः प्रयुक्तः वर्तते, तूष्णीं भव। परमात्मना भगवत्पादेन अत्रापि एकः आदेशः प्रदत्तः। भूधातोः लोट्लकारस्य मध्यमपुरुष एकवचनस्य क्रियापदमत्र प्रयुक्तं, त्वं तूष्णीं भव। बहवः महानुभावाः तादृशाः सन्ति ये प्रायः सम्पूर्णं श्रावणमासं यावत् मौनं धृत्वा ते तिष्ठन्ति। केचन जनाः, केचन महानुभावाः तादृशाः भवन्ति यत् चातुर्मासे तेषां मौनं भवति। एवं च गिरिकन्दरायां ये निवसन्ति ते साधवः तु आवर्षं मौनं धृत्वा तत्र तिष्ठन्ति, किन्तु आदर्शमौनं। तर्हि तत्र
भागवत विद्यापीठे अपि अस्माभिः दृष्टं वर्तते। तत्र पूज्य दादाजी चरणैः एकं कुटीरं निर्मितमासीत्। तस्य कुटीरस्य नाम आसीत् मौनमन्दिरम्। यदि कश्चित् जनः इच्छति मया अत्र स्थित्वा मौनेन स्थातव्यं वर्तते चेत् तत्र सर्वापि व्यवस्था भवति। तर्हि अत्र तूष्णीं भव अर्थात् मौनत्वं, मौनी भव। मनसि नियन्त्रणम् आगच्छति चेत् मौनं भवति। केवलं वाण्याः मौनं मौनं नास्ति, विचाराणामपि मौनं मौनं वर्तते, अर्थात् विचारशून्यत्वम्। विचाराः अपि न कर्तव्याः। निर्विचारात्मिका स्थितिः मौनं। विचाराणां मौनम्। अस्माभिस्तु केवलं वाण्याः मौनं, पुनः इंगितभावैः तु अस्माभिः वार्तालापः क्रियते एव। कदाचित् वयं न वदामः, वाण्या न वदामः, किन्तु आङ्गिकं भुवनं यस्य वाचिकं भुवनत्रयम् आहार्य चन्द्रतारादि तं नुमः सात्विकं शिवम्। तर्हि अत्र पुनः तदेव वक्तव्यं वर्तते, तदेव कथनीयमस्ति यत् मौनं सरलम् अस्ति, किन्तु वाण्याः सरलातिसरलं मौनं वाण्याः वर्तते। अस्माभिः विचार्यते ओ अहं तु आदीनं न वदामि। अस्माकम् आदरणीयाः परमश्रद्धेयाः श्री राजेशभाई महोदयाः येषाम् अद्य मौनं भवति, प्रतिपत्तिथौ ते मौनिनः भवन्ति। तर्हि प्रातःकालात् आरभ्य पुनः द्वितीयदिवसस्य प्रातःकालं यावत् मौनिनः भवन्ति, किन्तु अस्माभिः मौनात् कः उपदेशः प्राप्तव्यः वर्तते, मौनावस्थायामपि अस्माकम् आभ्यन्तरिता स्थितिः कीदृशी भवितव्या, तस्मिन् विषये उक्तम्। शास्त्रे तु तथा उक्तं वर्तते, मौनात् सत्यं विशिष्यते। एकः मनुष्यः आदीनं मौनं धरति, द्वितीयः मनुष्यः आदीनं सत्यभाषणं करोति चेत् भवतु अयं वदति अयं न वदति, अयं तूष्णीं स्थितः, किन्तु तथापि एतस्य भाषणं वरम् एतस्मात् मौनात् सत्यं विशिष्यते। एकः मनुष्यः तादृशः अस्ति यः उपवासं करोति, न किमपि खादति। एवं च एकः अपरः मनुष्यः अस्ति यः मिताहारी अस्ति, अर्थात् स्वल्पं भुनक्ति। तर्हि उपवासी यः वर्तते तस्मादपि अधिकः श्रेष्ठः अयमस्ति यः अल्पाहारं स्वीकरोति, न्यूनाहारं स्वीकरोति। तद्वद् वर्तते, तथा वर्तते। अतः मौनात् सत्यं विशिष्यते इति शास्त्रवचनं वर्तते। किन्तु शास्त्रेषु मौनस्य महिमा वर्णितः वर्तते, मौनस्य महिमा वर्णितः वर्तते। अतः कदाचित् मौनेन भाव्यं, किन्तु आदर्शमौनेन। भवतु कदाचित् वयं वदामः, किन्तु शास्त्रं वदामः, शास्त्रसिद्धान्तानां निरूपणं कुर्मः। लौकिकवार्ता क्रियते चेत् तु तस्य वर्णनस्य तु अवसरः एव नास्ति। शास्त्रमुच्यते चेत् तद् वचनं सुवचनम् अस्ति, किन्तु यदा शास्त्रमपि नोच्यते तस्मिन् समये यदि मनसि बहवः विचाराः आगच्छन्ति चेदपि तद् मौनं नास्ति, आदर्शमौनं नास्ति। विचाराणामपि स्थिरता इति मौनं, मानसिकं मौनं, वाचिकं मौनं न, वैचारिकं मौनं, मानसिकं मौनं प्रयत्नः कर्तव्यः। कदाचित् निमेषात्मकः कालः अपि मौनेन न गच्छति जागृतावस्थायाम्। इति कृत्वा परमात्मा कथयति, अहं रात्रौ निद्रां ददामि, कारणं तेन व्याजेन तु तव मौनं भविष्यति। स्वप्नावस्थायां पुनः अस्माकं मौनं न चलति। स्वप्नावस्थायामपि काचित् अस्माकं यात्रा चलति, वैचारिकी यात्रा चलति, तस्मिन् समये अपि मौनं नास्ति। किन्तु निद्रावस्थायां, प्रगाढनिद्रायां यदा भवामः, एवं च तुरीयावस्थायां यदा भवामः, तदानीम् आदर्शमौनं भवति।
तुरीयावस्थायाम् आदर्शमौनं भवति। तर्हि प्रत्येकं जनः आदर्शमौनं धरति एव, किन्तु जाग्रदावस्थायां न, तुरीयावस्थायां। निद्रावस्थायामपि मौनं वर्तते। केचन जनाः तु तादृशाः भवन्ति ये रात्रौ अपि प्रलपन्ति, निद्रायां प्रलपन्ति, निद्रायां वदन्ति। किमर्थं? दिवसे वक्तुम् अवसरः न सम्प्राप्तः इति कृत्वा ते रात्रौ वदन्ति। दिवसे तु अधिकं वदन्ति एव, किन्तु रात्रौ अपि वदन्ति। तर्हि अत्र तु मौनस्य चर्चा एव नास्ति। किन्तु भगवत्पादाः कथयन्ति आदर्शमौनम् इति कृत्वा अत्र शास्त्रेषु अपि बहुषु स्थानेषु उक्तं वर्तते तूष्णीं भव। तर्हि आदर्शमौनेन त्वया स्थातव्यम्। तुरीयावस्थायां तद् मौनं भवति। मौने मौनी, गुणिनि गुणवान्, पंडिते पंडितोऽसौ, अत्र तथा वर्तते। केचन महानुभावाः तादृशाः भवन्ति, ते मौनेन वार्तालापं कुर्वन्ति। महापुरुषाः तादृशाः भवन्ति। एकस्य यथा मौनं वर्तते, मौनेन वार्तालापः, शास्त्रार्थः अपि चलति, चर्चा अपि चलति, संवादं कुर्वन्ति। अपरः अपि जनः वर्तते, सः अपि समर्थमहापुरुषः अस्ति, तस्यापि मौनं वर्तते। किन्तु मौने मौनी, अस्माकं पुरस्तात् कश्चित् मौनी आगच्छति चेत् अस्माभिरपि मौनेन भाव्यम्। अस्माभिः तथा विचार्यते, तस्य मौनं वर्तते, मम तु नास्ति, अहं वदामि, भवान् श्रोतुं शक्नोति, शृणु। तथा न कर्तव्यं। कस्यचित् मौनमस्ति चेत् तेन सह मौनेन भाव्यम्। किन्तु मौनस्यापि एकः महिमा वर्तते। कथनस्य इदं तात्पर्यं, श्रावणमासे अस्माभिः कदाचित् तादृशः प्रयोगः कर्तव्यः। एकः दिवसः यापनीयः। महापुरुषाः यथा दिनमेकं, मासमेकं, संवत्सरमेकं आदर्शमौने ते तिष्ठन्ति, केवलं न वाण्याः। तर्हि अत्र उक्तं विलाप्याखण्डभावेन, अखण्डभावेन तूष्णीं भव, हे मुने सदा तूष्णीं भव। अत्र मुनिशब्दः प्रयुक्तः। एकः शब्दः अस्ति मनः, द्वितीयः शब्दः अस्ति मन्त्रः, तृतीयः शब्दः अस्ति मौनम्। तर्हि एतेषां सर्वेषामपि शब्दानाम् उत्पत्तिस्तु एकस्मात् स्थानात् एव सञ्जाता वर्तते। मौनं नाम मनसः मौनं। कारणं मौने मन शब्दः अस्ति एव। अर्थात मनसः यत् चाञ्चल्यं वर्तते, तत् चाञ्चल्यं यस्मिन् समये न भवति वा यस्मिन् समये नास्ति तद् मौनमस्ति। एवं च एकः शब्दः अस्ति मुनिः। तर्हि मनः, मन्त्रः, मौनं, मुनिः, एते सर्वेपि शब्दाः एकस्यैव कुलस्य वर्तते। सर्वेपि शब्दाः एकस्यैव कुलस्य। इमे सर्वेपि शब्दाः सन्ति तथैव। तर्हि मनसः नियन्त्रणं, मनसः चाञ्चल्यं येन त्रायते वा येन त्रातुं शक्यते सः मन्त्रः। तस्य मन्त्रस्य जपं कृत्वा कृत्वा या एका स्थितिः आगच्छति मनसः, तेन कारणेन तस्य संज्ञा भवति मुनिः। मनसि यस्य नियन्त्रणम् अस्ति सः मुनिः। मनसः यत् चाञ्चल्यं शास्त्रेषु दर्शितं वर्तते, तत् चाञ्चल्यं यस्मिन् नास्ति सः मुनिः। एवं च सः मुनिः, यः मुनिः सदा सर्वदा मौनी भवति। मौनं यस्यास्ति इति मुनिः। मुनिशब्दस्य इयमपि एका व्युत्पत्तिः वर्तते। मौनं यस्यास्ति इति मुनिः। अर्थात् मौने तिष्ठति, मौने तिष्ठति, न किमपि वदति। भगवत्पादाः कथयन्ति घटाकाशं महाकाशे इवात्मानं परात्मनि विलाप्याखण्डभावेन तूष्णीं भव सदा मुने। बहु उत्तमः शब्दः अत्र प्रयुक्तः, मुने। ज्ञानिनः, विद्वांसः, पण्डिताः
एवं च आत्मचिंतन परायणाः अपि समये समये ते मौनं धरन्ति। अर्थात मौनिनः कलहो नास्ति जाग्रतो नास्ति वैभयम्। पठतो नास्ति मूर्खत्वं जपतो नास्ति पातकम् मौनिनः कलहो नास्ति जाग्रतो नास्ति वैभयम्। मौनस्य बहवः लाभाः स्युः, किन्तु एकः लाभः कः वर्तते, महत्वपूर्णः लाभः, यः मौनी भवति तस्य कदापि केनापि सह कलहः न भवति। वयं तु कलिकाले निवसामः, कलिकाले जीवामः, अर्थात यत्र कलहः भवति स एव कलिः भवति। कलि शब्दस्य कः अर्थः, कलियुगे कलि शब्दस्य कः अर्थः, कलहः। यदि कलहः न कर्तव्यः अस्ति चेत् मौनेन भाव्यम्। मौनिनः कलहो नास्ति जाग्रतो नास्ति वै भयम्। यः जाग्रतः भवति तत्र भयं न भवति। पठतो नास्ति मूर्खत्वं, यः पठति सदा सर्वदा स मूर्खः न भवति। जपतो नास्ति पातकम्, यः कस्यचित् एकस्य मन्त्रस्य जपं करोति सः कदापि पातकी न भवति, पापं न लगति। तर्हि अनुष्टुप् छन्दसा सुभाषितकारेण बहु सम्यक् प्रकारेण 4 स्थानानि प्रदर्शितानि सन्ति। अस्माभिः तद् ज्ञेयं वर्तते, अनेन मार्गेण अस्माभिः गन्तव्यं वर्तते। तर्हि कश्चित् पृच्छति यद् मौनेन कः लाभः, मौनेन किं कर्तुं शक्यते, मौनेन किं स्यात्, अन्यत् किमपि स्याद् वा न स्यात्, आत्मज्ञानं भवेद् वा न भवेत्, किन्तु केनापि सह कलहः न भविष्यति, तत्तु एकं निश्चितं वर्तते। तर्हि एतादृशस्य मौनस्य अस्माभिः कदाचित् कदाचित् सान्निध्यं प्राप्तव्यम्। मनसः मौनम्, आदर्श मौनं, मनसि नियन्त्रणं। मन्त्रजपः अपि भवति किन्तु तत्र मुखं तु पिहितं भवति, किन्तु मुखे जिह्वा अपि चञ्चला न भवति, चलिता न भवति। तेन प्रकारेण यदि जिह्वा तिष्ठति, मनसि विचाराः नागच्छन्ति चेत् मौनं मौनं वर्तते। भगवत्पादाः कथयन्ति, हे मुने तूष्णीं भव, अयम् आदेशः प्रदत्तः इति कृत्वा अयं जनः अपि अत्र तूष्णताम् अर्थात् मौनं गच्छति। अर्थात इदं व्याख्यानं भगवतः श्री सोमनाथस्य चरणयोः समर्प्य 2 श्लोकाभ्यां सत्रमिदम् अस्माभिः परिसमाप्यते। वयं मौनिनः भवामः। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।